नमस्काराः। श्रूयते वा? श्रोतुप्रभवन्ति वा? श्रूयते। जयतीर्थ महोदयः सन्ति, सम्यक्। नमस्कार सर। नमस्ते नमस्ते। ओ देवी देवी भगिनी अस्ति। एवम्, अस्माकं BA बैच् अस्ति अत्र। एवम्, आरम्भं करोमि वा? एवं मया किञ्चित् पूर्वं नाम दिनद्वयं किञ्चित् प्रतिपादितमासीत् अस्मिन् विषये। पुनः दिनद्वयम् अहं नासन् इति कृत्वा मध्ये पाठः नासीत्। तर्कसङ्ग्रहदीपिका इति अस्माकम् अयं ग्रन्थः इदानीं निर्दिष्टः अस्ति। पश्यता, तर्कसङ्ग्रहदीपिका इत्याख्यः अयं ग्रन्थः श्रीमता अन्नंभट्टेन रचितः अयं ग्रन्थः। तत्र तर्कसङ्ग्रहः इति मूलग्रन्थः अस्ति, तस्यैव व्याख्यानमस्ति तर्कसङ्ग्रहदीपिका इति स्वेनैव लिखितं, बालानां सुखबोधाय एव। एतत् इदानीं ग्रन्थस्य आरम्भः। तर्कसङ्ग्रहे मुख्यम् उद्देश्यमस्ति पदार्थनिरूपणं। तत् पदार्थनिरूपणं मनसि निधाय इतोपि छात्राणां विशदतया ज्ञानं भवतु इति मनसि निधाय तर्कसङ्ग्रहदीपिका इत्याख्यः ग्रन्थः अन्नंभट्टेन प्रणीतः। तर्कसङ्ग्रहे अविद्यमानाः अपि विषयाः नाम इतोपि विस्तृततया प्रतिपादिताः इति अभिप्रायः। प्रथमतः सङ्ग्रहं पठित्वा तदनन्तरं दीपिकां प्रविशामः। तर्कसङ्ग्रहः एवमस्ति: निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः इति अस्ति। अस्य अभिप्रायः एवं वर्तते: निधाय हृदि विश्वेशं, विश्वस्य ईशः विश्वेशः, तं विश्वेशं, विश्वेशं नाम भगवन्तं हृदि निधाय। अत्र एवं चिन्तनं भवितुम् अर्हति, विश्वेशं हृदि निधाय इति कथं सम्भवति? विश्वेशः इत्युक्तौ नाम परमात्मा, तं हृदि निधाय इति कथं सम्भवति? निधाय इति शब्दस्य कः अर्थः? एकत्र सम्यक् संस्थापयामः इति खलु। किं तत् किमपि भूतले पुस्तकं संस्थापितम् इति वदस्ति वा? नास्ति। तर्हि विश्वेशं हृदि निधाय इति कथं स्यात् इत्युक्तौ तत्र व्याख्यानं क्रियते निधाय इति शब्दस्य नितरां तद्ध्यानपरो भूत्वा इति। नाम विश्वेशं हृदि निधाय इत्यस्य सर्वदा परमात्म विषयक ज्ञानपरः भूत्वा इति तस्य अर्थः। अपरमस्ति निधाय हृदि विश्वेशं विधाय गुरुवन्दनम् इत्यस्ति। विधाय गुरुवन्दनम् इत्यस्य अभिप्रायः कः? गुरुवन्दनमपि सः कृतवान्। यथा देवः नमस्कृतः तद्वत् गुरोः अपि नमस्कारः आवश्यकः। अस्माकं शास्त्रम् एवं वक्ति, यस्य देवे पराभक्तिः यथा देवे तथा गुरौ तस्येते अकथिताः अपि अर्थाः प्रकाश्यन्ते महात्मनः। नाम यथा देवता नमस्कारः विहितः अस्ति तद्वत् गुरुनमस्कारः अपि विहितः अस्ति, तदपि कर्तव्यमेव इति। अतः सः आदौ देवता नमस्कारं कृत्वा तदनन्तरं गुरुवन्दनं च विधाय इदानीं प्रतिज्ञां करोति। किम् इत्युक्तौ मया तर्कसङ्ग्रहः इत्याख्यः ग्रन्थः क्रियते इति। किमर्थं क्रियते इत्युक्तौ बालानां सुखबोधाय। अत्र बालानां सुखबोधाय इत्यस्य अयम् अभिप्रायः। बालाः इत्युक्तौ ये क्रीडन्ति वा स्तन्यपानं कुर्वन्ति तादृशः बालः अत्र बालशब्देन न विवक्षितः अस्ति, अपि तु यः अधीत काव्यव्याकरणादिमान् अनधीतन्यायशास्त्रं सः अत्र बालशब्देन विवक्षितः। तथा च तादृशबालानां कृते किञ्चित् मोदः भवतु, सुखेन तेषां बोधः भवतु इति मनसि निधाय मया किं कृतमस्ति, तर्कसङ्ग्रहः इत्याख्यः ग्रन्थः इदानीं तस्य रचना क्रियते। दीपिका मङ्गलाचरणमस्ति
विश्वेश्वरं साम्बमूर्तिं प्रणिपत्य गिरां गुरुं टीकां शिशुहितां कुर्वे तर्कसंग्रह दीपिकाम् इत्यस्ति। अस्य अभिप्रायः अस्ति, अत्रापि पश्यता, स्वयं ग्रन्थकारः तर्कसंग्रहाख्यं ग्रन्थं रचितवान्, तत्र मङ्गलाचरणं कृतवान्, पुनः व्याख्यानरूपेण सैव तर्कसंग्रह दीपिकाम् आरचयति, तत्रापि मङ्गलाचरणं करोति। विश्वेश्वरं साम्बमूर्तिम्, अम्बया सहितं भवति साम्बं, पार्वती परमेश्वरयोः ध्यानमत्र क्रियते। साम्बमूर्तिं विश्वेश्वरं हृदि निधाय प्रणिपत्य ततः परं गिरां गुरुम् इत्युक्तो गिरां गुरुम् इत्युक्तो सरस्वती इत्यर्थः। तत्र वागभिमानिनी सरस्वती भवति, तस्याः अपि प्रार्थनामत्र विधाय मया तर्कसंग्रह दीपिका इत्याख्यः ग्रन्थः मया इदानीं क्रियते, तस्य आरम्भः क्रियते मया। किमर्थम् इत्युक्तौ इयं टीका नाम अस्य उपयोगः कः इत्युक्तौ तत्र उच्यते टीकां शिशुहितां कुर्वे। अत्रापि शिशु इति शब्दस्य सैव अर्थः, यथा बाल इति शब्दार्थः अस्माभिः प्राक् चिन्तितः, तद्वदेव शिशुहितां कुर्वे तर्कसंग्रह दीपिकाम् इति ग्रन्थः इदानीम् आरब्धः अस्ति। पश्यता, सामान्यतः यत्किमपि शास्त्रं वयं पठामः वा शास्त्रे एकं ग्रन्थं स्वीकृत्य वयं प्रविशामः, तत्काले अस्माकं ग्रन्थ आदौ मङ्गलाचरणं भवति। किमर्थं मङ्गलाचरणं कर्तव्यम् इति प्रश्नः। मङ्गलाचरणं तावत् किमर्थं क्रियते इत्युक्तौ अस्माकं विघ्नानां नाशः भवतु, सुखेन ग्रन्थस्य समाप्तिः भवतु इति किं क्रियते? मङ्गलाचरणं क्रियते। पुनश्च मङ्गलाचरणं कृत्वा तत् कुत्र ग्रन्थे तस्य निबन्धनं क्रियते। तत् किमर्थं? मङ्गलम् अनुष्ठितं, मङ्गलानुष्ठानं तु सम्पन्नं खलु, तर्हि ग्रन्थे तस्य निबन्धनं किमर्थम् इत्युक्तौ शिष्यशिक्षायै ग्रन्थतो निबध्नाति। शिष्यानां शिक्षा इत्युक्तौ दण्डः इति नार्थः। शिक्षा इति शब्दस्य अयमर्थः शिष्यानां बोधनं, नाम शिष्यानामपि एवं ज्ञानं भवतु। यदि ते अपि कदाचित् अग्रे गत्वा ग्रन्थान् लिखन्ति, तत्काले तेषामपि निर्विघ्नतया अस्य ग्रन्थस्य परिसमाप्तिः भवतु इति ते जानन्तु इति मनसि निधाय किं कृतमस्ति? स्वयं ग्रन्थकारः आदौ मङ्गलाचरणमपि कृतवान्, कृत्वा ग्रन्थे तस्य निबन्धनमपि सः करोति। तदेव अत्र पङ्क्तौ अस्ति, पश्यता, चिकीर्षितस्य ग्रन्थस्य कर्तुम् इच्छा चिकीर्षा। चिकीर्षितः इत्युक्तौ इच्छा विषयीभूतः यः ग्रन्थः, तर्कसंग्रहः अथवा तर्कसंग्रह दीपिका इत्याख्यः ग्रन्थः, तस्य ग्रन्थस्य निर्विघ्न परिसमाप्त्यर्थं, नाम विघ्नध्वंसद्वारा अस्य विघ्नानां नाशः भवतु, तदुत्तरं समीचीनतया अस्य ग्रन्थस्य समाप्तिः भवतु इति निर्विघ्न परिसमाप्त्यर्थं शिष्टाचारानुमित श्रुतिबोधित कर्तव्यताकम् इष्टदेवता नमस्कारात्मकं मंगलं शिष्यशिक्षायै ग्रन्थतो निबध्नाति निधायेति। चिकीर्षितं निबध्नन् चिकीर्षितं प्रतिजानीते निधायेति इति अस्ति। अत्र किञ्चित् सम्यक् पश्यामः। शिष्टाचारानुमित श्रुतिबोधित कर्तव्यताकम् एवं इष्टदेवता नमस्कारात्मकं मंगलम्। सः किं करोति? निर्विघ्न परिसमाप्त्यर्थं मंगलानुष्ठानं करोति। तच्च मंगलं कीदृशमस्ति इत्युक्तौ शिष्टाचारानुमित श्रुतिबोधित कर्तव्यताकम्। शिष्टानाम् आचारः, आचारेण अनुमिता या श्रुतिः तादृश श्रुत्या बोधितं श्रुतिबोधित कर्तव्यताकं भवति मंगलम्।
स्थूलतया अस्य अभिप्रायः एवं वर्तते, यदि कश्चन अनुष्ठाने प्रवर्तते चेत् कथं भवति, सः किमपि अज्ञात्वा तु न प्रवर्तते, तस्य तत्र प्रवर्तनं न भवति। सः किञ्चित् धर्माचरणं करोति इत्युक्तौ ज्येष्ठाः इदं कुर्वन्ति, इदं कृतवन्तः, अस्मज्ज्येष्ठाः इदं गृहे अस्य पालनं कुर्वन्ति, तत् सः दृष्टवान्, दृष्ट्वा सोऽपि तत्र प्रवर्तते। ते ज्येष्ठाः ये सन्ति ते कथं तदा अनुष्ठानं कुर्वन्ति इत्युक्तौ तज्ज्येष्ठाः, एवं परम्परा अस्ति। तर्हि मूलं कुत्र गच्छति इत्युक्तौ तत्र ऋषयः भवन्ति। ऋषीणाम् अनुष्ठानं किं कथं भवेत् इत्युक्तौ तत्तु वेदमूलं, श्रुतिमूलं। ते तद् ज्ञात्वा कुर्वन्ति। कश्चन अनुष्ठानं करोति इत्युक्तौ वयम् एतत् चिन्तयामः, व्यर्थं तु नास्ति, इदं निरर्थकं तु नास्ति, तर्हि अत्र किमपि प्रमाणं स्यात्। यः ज्येष्ठः, लोकस्तदनुवर्तते खलु, अतः यः ज्येष्ठः इदं करोति तर्हि सः तु व्यर्थं न करोति, तर्हि तत्र किमपि प्रमाणं स्यात्। अयं तु सम्यक् ज्ञातवान्, तत्र विदितशास्त्रज्ञः, सम्यक् शास्त्रं विदितवान्, अतः सः तत्र वेदादिकं पठित्वा तत्र यद् अनुष्ठेयमिति उक्तमस्ति तत् सः तद् ज्ञात्वा सः करोति इति श्रुतिबोधित, सामान्यतः मया उक्तं, श्रुतिबोधितकर्तव्यताकम् इष्टदेवता नमस्कारात्मकं मङ्गलम्। इष्टदेवता नमस्कारात्मकं मङ्गलं, स्वस्य इष्टः कश्चन देवः अस्ति, तस्य नमस्कारं करोति। अत्र किञ्चित् पश्यामः, नमस्कारः त्रिविधः, तत्र किम् आशीर्वादात्मकं, वस्तुनिर्देशात्मकं, तत्र नमः इति नमस्कारात्मकम्, आशीर्वादात्मकं, वस्तुनिर्देशात्मकम् इति। अत्र नमस्कार मङ्गलं त्रिविधं, क्षम्यतां, मङ्गलं त्रिविधं, नमस्कारात्मकम्, आशीर्वादात्मकम् एवं वस्तुनिर्देशात्मकम् इति। अत्र प्रकृते ग्रन्थे तेन एवं निर्दिष्टमस्ति, मया नमस्कारात्मकं मङ्गलं शिष्यशिक्षायै ग्रन्थतो निबध्नाति। नमस्कारात्मकं मङ्गलम् इत्यस्य अभिप्रायः कः? यत्र नमः नमः इत्यादि शब्दः यत्र श्रूयते तत्र नमस्कारात्मकं मङ्गलम् इति चिन्तयामः। आशीर्वादात्मकं मङ्गलम् इत्यत्र इति अस्य अभिप्रायः कः? सा मां पातु सरस्वती भगवती निःशेषजाड्यापः इत्यादि स्थलेषु वयम् इदं ज्ञातुं शक्नुमः। अत्र भगवत् नाम सरस्वत्याः आशीर्वादः अस्माकम् उपरि भवतु इति, सा मां पातु सरस्वती इति आशीर्वादात्मकं मङ्गलम्। वस्तुनिर्देशात्मकं मङ्गलं कुत्र भवति इत्युक्तौ साक्षात् ग्रन्थे वयं प्रविशामः। तत्र किम् अस्तुत्तरस्यां दिशि देवतात्मा, हिमालयो नाम नगाधिराजः, पूर्वापरो तोयनिधिवगाह्य स्तुतः पृथिव्या इव मानदण्डः, एवं खलु कुत्रत्यः अयं श्लोकविशेषः? कुमारसम्भवे, सम्यक् स्मृतवती। एवम् इति साक्षात् विषये तस्य प्रवेशः, परन्तु मङ्गलरूपम् अस्ति। तथा च मङ्गलं त्रिविधं, तत्र नमस्कारात्मकं मङ्गलम् अनेन सम्प्रति अनुष्ठितमस्ति। मङ्गलं शिष्यशिक्षायै ग्रन्थतो निबध्नाति, निबद्धं चिकीर्षितं प्रतिजानीते। तस्य अभीप्सितमिदस्ति, तस्य प्रतिज्ञाम् इदानीं करोति। इतः परं ग्रन्थे प्रवेशः भवति। मया आदौ उक्तं, सर्वत्र मङ्गलस्य अनुष्ठानं भवति, अनुष्ठानानन्तरं ग्रन्थे तस्य निबन्धनमपि भवति। इदानीम् आक्षेपः अस्ति, किमर्थं मङ्गलस्य अनुष्ठानं कर्तव्यम्? कश्चन वदति नाम समाप्तिः भवति मङ्गलानुष्ठानेन, अतः समाप्त्यर्थं मङ्गलम् अनुष्ठेयम्। परन्तु इदं सम्यक् नास्ति। मङ्गलं ननु मङ्गलस्य समाप्तिसाधनत्वं नास्ति। आक्षेपः सर्वदा किं भवति, तूष्णीं मङ्गलाचरणं कुर्मः इति कश्चन वदति, गुरुः वदति, शिष्यः अस्तु एवं मङ्गलाचरणं कुर्मः, तावदेव भवति वा? किमर्थं मङ्गलाचरणं कर्तव्यं? तस्य कः उपयोगः अस्ति? मङ्गलाचरणेन किं फलं लभ्यते इत्यादिकम् यदि चर्चारूपेण चलति तर्हि मङ्गलं यदा गुरुः उत्तरं ददाति खलु, सप्रमाणं यदा सः बोधयति तदा ज्ञायते, तर्हि मङ्गलस्य अनुष्ठानेन एतावत् फलमस्ति, तर्हि मङ्गलम् अनुष्ठेयमेव इति सः जानाति। अतः एवं प्रश्नोत्तररूपेण
ननु मङ्गलस्य समाप्तिसाधनत्वं नास्ति। किमर्थं मङ्गलस्य अनुष्ठानं कर्तव्यम्? मङ्गले कृतेपि कादम्बर्यादौ तत्र अहम् इदं बोधयामि, सर्वत्र पुस्तकेषु कादम्बरी किरणावली इति तत्र मुद्रितमस्ति खलु, तत् किञ्चित् वैपरीत्यं कर्तव्यं। नाम मङ्गले कृतेपि कादम्बर्यादौ समाप्त्यदर्शनात्, मङ्गल अभावेपि किरणावल्यादौ समाप्तिदर्शनात् इत्येव तत् स्यात्। सर्वत्रापि प्रिण्ट् मिस्टेक् अस्ति तत्, अतः शोधनं कुर्वन्तु सर्वे। मङ्गले कृतेपि कादम्बर्यादौ, मङ्गलाभावेपि किरणावल्यादौ च समाप्तिदर्शनात् इति अभिप्रायः। अत्र किं वक्तुं सः प्रवर्तते इत्युक्तौ, यदा मङ्गलम् अनुष्ठितं भवन्तः किं वदन्ति, मङ्गलेन समाप्तिर्भवति, अतः समाप्तिं प्रति मङ्गलं कारणम् इति वदन्ति, एवं खलु? परन्तु इदं सम्यक् नास्ति। यतोहि मङ्गले कृतेपि कादम्बर्यादौ समाप्तिर्न दृष्टा। इदानीं किञ्चित् कार्यं भवति, तं प्रति इदं कारणमिति कदा अस्माभिः निश्चयितुं शक्यते इत्युक्तौ अन्वयव्यतिरेकाभ्यां। तण्डुलमस्ति तर्हि ओदनं भवति, एवं खलु? यदि तण्डुलं नास्ति तर्हि ओदनं न भवति, तर्हि ओदनं प्रति तण्डुलं कारणम् इत्यागतम्। एतावत्तु मनसि अस्ति खलु अस्माकं? तद्वत् समाप्तिं प्रति मङ्गलं कारणम् इति कैश्चित् उक्तम्। अस्तु, अस्य अनुष्ठानं कुर्मः इतः परं, परन्तु अन्वयव्यतिरेकद्वयमपि अस्माभिः दृष्टम्। मङ्गले कृतेपि कादम्बर्यादौ समाप्तिः न जाता, मङ्गल अभावेपि किरणावल्यादौ समाप्तिर्जाता। पङ्क्तौ तु एतावदस्ति, एतावदेव न चिन्तनीयम्, इतोपि किञ्चित् चिन्तनीयम् अस्मिन् विषये। मङ्गलं समाप्तिकारणम् इति कारणताग्रहः अस्ति। किमस्ति? कारणताग्रहः। ग्रहः इत्युक्तौ ज्ञानं, कारणताविषयकज्ञानमिदं। मङ्गलं समाप्तिकारणम्। एतादृशकारणताग्रहं प्रति कस्य कारणत्वं वर्तते? अस्माकम् इदानीम् एतदुत्पादनीयमस्ति, मङ्गलं समाप्तिकारणम्। इदं अयं कारणताग्रहः। एतत् प्रति इदानीम् अन्वयसहचारः एवं व्यतिरेकसहचारः इति ज्ञानद्वयम् अपेक्षते। कारणताग्रहः यदि उत्पादनीयः तर्हि किमपेक्षते? अन्वयसहचारग्रहः एवं व्यतिरेकसहचारग्रहः, एतदुभयं कारणम्। अन्वयसहचारः एवं व्यतिरेकसहचारः इत्यस्य अभिप्रायः कः? लक्षणम् अग्रे पश्यामः। सामान्यतः स्वरूपम् इदानीं चिन्तयामः। तत्सत्त्वे तत्सत्त्वम् इति किमस्ति? इदम् अन्वयसहचारः। ओके, तत्सत्त्वे तत्सत्त्वम् इति अन्वयसहचारः। तदभावे तदभावः इति इदं किमस्ति? व्यतिरेकसहचारः। व्यतिरेकसहचारः अस्ति। तर्हि तत्सत्त्वे तत्सत्त्वम् अन्वयसहचारः, तदभावे तदभावः इति व्यतिरेकसहचारः। अस्य अभिप्रायः अत्र समन्वयं पश्यामः इत्युक्तौ कारणसत्त्वे कार्यसत्त्वम्, कारण अभावे कार्यस्यापि अभावः, एवमस्ति। इदं किं भवति इत्युक्तौ कारणताग्रहं सम्पादयति। सम्यगस्ति? मङ्गलसत्त्वे समाप्तिसत्त्वम्, मङ्गल अभावे समाप्त्यभावः इति अन्वयसहचार व्यतिरेकसहचारज्ञानं यदि अस्ति तदा अस्माकं किं भवति? किम् उत्पद्यते अग्रे गत्वा? मङ्गलं समाप्तिकारणम् इति कारणताग्रहः उत्पद्यते। सम्यगस्ति? तत्र अवगच्छन्ति खलु? अत्र कश्चन क्लेशः अस्ति। पङ्क्तौ तु किं पश्यामः वयं? साक्षात् सः इदम् उक्तवान्, तत्र मङ्गलस्य समाप्तिसाधनत्वं नास्ति, मङ्गले कृतेपि कादम्बर्यादौ, मङ्गलाभावेपि किरणावल्यादौ इति ग्रन्थः प्रविष्टः। इदम् एतद् आर्डर् प्रकारं वयं चिन्तयामः। मङ्गलं समाप्तिकारणमिति कारणताग्रहः,
तादृशकारणताग्रहं प्रति अन्वयसहचारग्रहस्य व्यतिरेकसहचारग्रहस्य च कारणत्वं वर्तते। परन्तु इदानीम् अन्वयसहचारग्रहः अथवा व्यतिरेकसहचारग्रहः अथवा इति नास्ति, उभयमपि अपेक्षते एव। एतदुभयमपि इदानीं नोत्पद्यते। किमर्थमित्युक्तौ अन्वयव्यभिचार व्यतिरेकव्यभिचारग्रहस्य सत्त्वात्। कथमस्ति? अन्वयव्यभिचारज्ञानं व्यतिरेकव्यभिचारज्ञानम् अन्वयसहचारज्ञानं व्यतिरेकसहचारज्ञानं च प्रतिबध्नाति। मया गतपाठेऽपि किञ्चित् उदाहरणं प्रदत्तमासीत्। वह्निः उष्णः इति यस्य ज्ञानं वर्तते तस्य वह्निः अनुष्णः अथवा शीतः इति ज्ञानम् उत्पद्यते वा तस्य? तादृशग्रहं प्रति इदं ज्ञानं प्रतिबन्धकं खलु। यस्य वह्निः उष्णः इति ज्ञानमस्ति तर्हि कदाचित् तस्य वह्निः अनुष्णः इति ज्ञानं भवति वा? नैव भवितुमर्हति। तत् ज्ञानं प्रति इदं ज्ञानं प्रतिबन्धकमस्ति। तद्वदत्रापि अन्वयव्यभिचारग्रहः किं करोति इत्युक्तौ अन्वयसहचारग्रहं प्रतिबध्नाति। व्यतिरेकव्यभिचारग्रहः किं करोति इत्युक्तौ व्यतिरेकसहचारग्रहं प्रतिबध्नाति। पश्यतः, व्यतिरेकव्यभिचारः इत्यस्य अभिप्रायः कः? कारण अभावेऽपि कार्योत्पत्तिः। अन्वयव्यभिचारः इत्यस्य अभिप्रायः कः? कारणसत्त्वेऽपि कार्याभावः। सम्यक् तत्र अवगम्यते? व्यतिरेकव्यभिचार इति शब्दस्य कः अर्थः? कारण अभावेऽपि कार्यस्य उत्पत्तिः। अन्वयव्यभिचारः इत्यस्य अभिप्रायः कः? कारणसत्त्वेऽपि कार्याभावः। प्रकृते तदेव तेन प्रदर्शितमस्ति। साक्षात् सः अन्ततो गत्वा विद्यमानं सः प्रदर्शितवान्। मंगलाभावेऽपि किरणावल्यादौ मंगलसत्त्वेऽपि कादम्बर्यादौ स्वाप्तिदर्शनात् इति। तर्हि अनेन किं जातं? व्यतिरेकव्यभिचारः एवं अन्वयव्यभिचारश्च प्रदर्शितः। मंगलसत्त्वेऽपि कादम्बर्यादौ किं नोत्पन्नं? समाप्तिर्नोत्पन्ना। अतः किं जातम्? अन्वयव्यभिचारः उत्पन्नः। एवं किरणावल्यादौ तावत् मंगल अभावेऽपि समाप्तिर्दृष्टा। अतः कारण अभावेऽपि कार्यस्य उत्पत्तिर्दृष्टा इति कृत्वा व्यतिरेकव्यभिचारः। तथा च किं जातम्? अन्वयव्यभिचारज्ञानं व्यतिरेकव्यभिचारज्ञानं च इदानीं स्थलद्वये सम्पादितम्। अतः एतादृशव्यभिचारज्ञानद्वयं सहचारज्ञानद्वयं प्रतिबध्नाति। सहचारज्ञानद्वयमिति नोत्पद्यते। अन्वयसहचारज्ञानम् एवं व्यतिरेकसहचारज्ञानं यदि नोत्पद्यते तर्हि मंगलं समाप्ति कारणम् इति कारणताग्रहः उत्पद्यते वा? एकैकत्र लिङ्क् अस्ति। मंगलं समाप्ति कारणम् इति कारणताग्रहः यदि उत्पादनीयः तर्हि तं प्रति एतत् सहचारज्ञानद्वयं कारणं भवति, कारणे भवतः। ओके, परन्तु तादृशकारणद्वयं यदस्ति तं प्रति प्रतिबन्धकज्ञानद्वयमस्ति। तद् ज्ञानद्वयं यदि प्रतिबध्नाति तदा एतादृश सहचारज्ञानद्वयं नोत्पद्यते। यदि सहचारज्ञानद्वयं नोत्पद्यते तर्हि मंगलं समाप्ति कारणम् इति कारणताग्रहः यः अस्ति सः कारणताग्रहः अपि नोत्पद्यते इति अन्ततो गत्वा तत्र आगन्तव्यम् अस्माभिः। पश्यत, इदानीम् एकवारं पङ्क्तिं पठामः। ननु मंगलस्य समाप्ति साधनत्वं नास्ति। सः साक्षात् प्रतिबन्धिमेव उक्तवान्। पश्यतु भद्रा, मंगलस्य समाप्ति साधनत्वं नास्ति, निषेधमेव सः करोति। कथं? ग्रहः तु अस्माकम् एव अपेक्षते मंगलं समाप्ति साधनम् इति, परन्तु अत्र सः बाधं वदति। मंगलस्य समाप्ति साधनत्वं नास्ति। किमर्थमित्युक्तौ मंगले कृतेऽपि कादम्बर्यादौ मंगल अभावेऽपि किरणावल्यादौ समाप्तिदर्शनात् इति अन्वयव्यतिरेकाभ्यां व्यभिचारात् इति चेत् न। तस्य वारणक्रमः तु एवमस्ति। अत्र अन्वयव्यभिचारोऽपि नास्ति, व्यतिरेकव्यभिचारोऽपि नास्ति इति वारणं कर्तव्यं। ट्रिक् अस्ति इदं, तावदेव। सम्यक् इदम् आलोचयन्तु। कथं क्रमः तेन प्रदर्शितः तद् आर्डर् अनुसारेणेव अस्माभिः गन्तव्यम्। ओके, तर्हि अत्र व्यभिचारद्वयं तेन प्रदर्शितं,
सहचारद्वयं नोत्पद्यते, सो अन्ततो गत्वा कारणताग्रहः नोत्पद्यते। एवं क्रमः अस्ति खलु। तर्हि व्यभिचारद्वयं नास्ति इति वक्तव्यं। तर्हि व्यभिचारद्वयं नास्ति चेत् सहचारज्ञानद्वयम् उत्पद्यते। सहचारज्ञानद्वयम् यदि उत्पद्यते तर्हि कारणताग्रहः उत्पद्यते, तावदेव। कथम् इदानीं व्यभिचारद्वयं नास्ति इति प्रतिपादनीयमस्ति अस्माभिः। पश्यतः, कादम्बर्यादौ आदौ किमस्ति, किरणावल्यादौ विघ्नबाहुल्यात् समाप्त्यभावः यत्तेन उक्तं इदं वैपरीत्यमस्ति खलु, कादम्बर्यादौ इति वक्तव्यम्। एवं कादम्बर्यादौ विघ्नबाहुल्यात् समाप्त्यभावः। मङ्गलम् अस्ति परन्तु कादम्बरी ग्रन्थे समाप्तिस्तु न भवति इति सः वदति, एवं खलु। तत्र वस्तुगत्या किमस्ति इत्युक्तौ मङ्गलमस्ति अस्तु, परन्तु विघ्नबाहुल्यात् तत्र समाप्तिर्न भवति। एकं किञ्चित् मङ्गलाचरणं तेन एतावत् लघु मङ्गलाचरणम् अनुष्ठितमस्ति, परन्तु तस्य एवं राशिर्वर्तते, विघ्नराशिः। मङ्गलमस्ति परन्तु सम्पूर्णविघ्नध्वंसः जातो वा तत्र? नास्ति। इदानीं समाप्तिः कारणमित्युक्तौ तं प्रति समाप्तिः अस्माकं कार्यं, तं प्रति कारणं नाम यावन्ति विघ्नानि सन्ति सर्वेषामपि उपशमनं भवेत्, एवं खलु। परन्तु अत्र नास्ति, विघ्नबाहुल्यादेव तत्र समाप्तिर्न दृष्टा, न जाता इति। नाम मङ्गलम् अस्ति इत्यस्य वस्तुतः अत्र कारणमेव नास्ति इत्यर्थः। कारणसत्त्वेपि कार्यं नास्ति इति तैः उच्यते खलु, कारणं नास्ति अत्र। नाम यावदपेक्षते तावत् मङ्गलम् अत्र अस्ति वा? नास्ति। मया गतपाठे एवम् उदाहरणमपि दत्तमासीत्। कश्चन केन्सर् रोगी अस्ति, सः क्रोसिन् स्वीकरोति चेत् सम्यक् भवति वा तस्य? नास्ति। तस्य रोगः यादृशः अस्ति तथा मेडिकेशन् तेन स्वीकार्यम्। अस्तु, मम एवं रोगविशेषः अस्ति, अहं डोलो 650 स्वीकरोमि इति चेत् उपशमनं भवति वा? तर्हि तथा चिकित्सा कार्या तेन, एवं खलु। तथा विघ्नः तत्र वर्तते इत्युक्तौ यथा विघ्नानां नाशः भवति तथा तेन मङ्गलानुष्ठानं कर्तव्यं। परन्तु अस्य मङ्गलं न्यूनमस्ति, विघ्नाः अधिकाः सन्ति, अतः यावदपेक्षते तावत् मङ्गलं तु नास्ति। अतः मङ्गलमपि नास्ति कादम्बरी ग्रन्थे, समाप्तिरपि न जाता, कारणमपि नास्ति, कार्यमपि नास्ति इति। किरणावली ग्रन्थे तावत् तथा नास्ति। किरणावली ग्रन्थे कथमस्ति, ग्रन्थात् बहिरेव तेन मङ्गलाचरणं कृतमस्ति। नाम सः ग्रन्थकारः सर्वदा शिष्यशिक्षायै ग्रन्थतो निबध्नाति इति नास्ति, सः तद् अमुमंशं नैव कृतवान्। सः ग्रन्थे तस्य निबन्धनं सः न कृतवान्, परन्तु ग्रन्थात् बहिः तस्य मङ्गलं तु अस्ति। अतः मङ्गलमस्ति, समाप्तिर् तत्र दृष्टा जाता, कारणमपि अस्ति, कार्यमपि वर्तते। अतः किं जातं, व्यभिचारज्ञानद्वयं यदस्ति, व्यभिचारज्ञानद्वयं सहचारज्ञानं प्रतिबध्नाति इति नास्ति, व्यभिचारज्ञानद्वयमेव नास्ति। इदानीम् उभयत्रापि कारणं नास्ति, अतः कार्यमपि नोत्पन्नम् इत्येव। तथा च किं जातं, व्यभिचारज्ञानद्वयम् अत्र नास्ति, तेन प्रतिबन्धकज्ञानद्वयं नास्ति इति कृत्वा किं भवति, सहचारज्ञानद्वयम् उत्पद्यते। सहचारज्ञानद्वयम् उत्पद्यते इति कृत्वा अन्ततो गत्वा किं भवति इत्युक्तौ मङ्गलं समाप्तिकारणम् इति कारणताग्रहः उत्पद्यते। तदेव उक्तं, पुनः पङ्क्तिं पठामः। किरणावल्यात् कादम्बर्यादौ विघ्नबाहुल्यात् समाप्त्यभावः। किरणावल्यादौ ग्रन्थात् बहिरेव मङ्गलं कृतम्, अतः न व्यभिचारः इति। तथा च किं जातम्, अन्ततो गत्वा एतावता प्रबन्धेन किं चिन्तितमस्माभिः, किं चिन्तितमित्युक्तौ मङ्गलं समाप्तिकारणम् इति कारणताग्रहः। तादृशकारणताग्रहं प्रति सहचारज्ञानद्वयं कारणं, तादृशसहचारज्ञानद्वयं प्रति प्रतिबन्धकमस्ति व्यभिचारज्ञानद्वयं। तादृशव्यभिचारज्ञानद्वयम् अस्ति इति कृत्वा सहचारज्ञानद्वयं नोत्पद्यते, तेन कारणताग्रहः नोत्पद्यते इति आसीत्, परन्तु अत्र व्यभिचारद्वयमेव नास्ति। अतः व्यभिचारग्रहः अत्र न प्रतिबन्धकः भवति, ग्रहौ न प्रतिबन्धकौ। तेन प्रतिबन्धकस्य अभावात् किं भवति, सहचारज्ञानद्वयम् उत्पद्यते। सहचारज्ञानद्वयं यदि उत्पद्यते तेन कारणताग्रहः उत्पद्यते। तथा च किं जातं, मङ्गलं समाप्तिकारणम् इति सिद्धम्।
सम्यगस्ति अवगतं वा अस्तु अत्र समापयामः वा अन्येषां कक्षा कदा अस्ति